श्री गणाधिपति पंचरत्न स्तोत्र। सरागि लोक दुर्लभम विरागि लोक पूजितम सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत् पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं। गिरीन्द्रजामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं। शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं। नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामि तं विभूयते। गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागि लोक दुर्लभम विरागि लोक पूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत् पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं। गिरीन्द्रजामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं। शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं। नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं। श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामि तं विभूयते। गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागि लोक दुर्लभम विरागि लोक पूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत् पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं। गिरीन्द्रजामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबाल। सकलसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रिया हरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं क्षमादिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रियाहरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं क्षमादिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रियः सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रियाहरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं क्षमादिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रियः सुसूनवो न संशयः। सरागि लोक दुर्लभम विरागि लोक पूजितम सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत् पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसंभवं समाधिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागि लोक दुर्लभम विरागि लोक पूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत् पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसंभवं समाधिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागि लोक दुर्लभम विरागि लोक पूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरा गुरुं श्रिया हरिं जयन्ति यत् पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददान भास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं। प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः। सरागिलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकं गिरागुरुं श्रियाहरिं जयन्ति यत्पदार्चकाः नमामि तं गणाधिपं कृपापयः पयोनिधिं गिरीन्द्रजामुखाम्बुज प्रमोददानभास्करं करीन्द्रवक्त्रमानता घसङ्घवारणोद्यतं सरीसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिं शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनम्रपङ्क्तये चकासतं चतुर्भुजः विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपं नराधिपत्वदायकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसत्श्रेणिं विकारशून्यमानसः हृदा सदा विभावितं मुदा नमामि विघ्नपं श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिः सदार्चितं क्षमानिधिं गणाधिपं रमाधवादिपूजितं यमान्तकात्मसम्भवं समाधिषड्गुणप्रदं नमामि तं विभूयते गणाधिपस्य पञ्चकं नृणामभीष्टदायकं प्रणामपूर्वकं जनाः पठन्ति ये मुदायुताः भवन्ति ते विदां पुरः प्रगीतवैभवाजवात् चिरायुषोऽधिकः श्रेयस् सुसूनवो न संशयः।